षट्चत्वारिंशः सर्गः सर्गं 46 पञ्चसेनापतिवधः। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारः चकारमतिमुत्तमां सविरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसं प्रघसं भासकर्णं च पञ्चसेनाग्रनायकान् सन्दिदेशदशग्रीवो वीरान्नय विशारदान् हनुमद्ग्रहणव्यग्रान् वायुवेगसमान्युधि यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गा सकपिशास्यतामिति यत्तैश्च खलु भाव्यं स्यात् तमासाद्यवनालयम् कर्म चापि समाधेयं देशकालाविरोधिनम् न ह्यहं तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहं भवेदिन्द्रेण वा सृष्टम् अस्मदर्थं तपोबलात् स नागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैः मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविदादयः नैवं तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहौ न रूपपरिकल्पनं महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्ताय क्रियतामस्य निग्रहः कामन् लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतस्थातुं न पर्याप्तारणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्ष्यः प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुताशसमतेजसः रथैर्मत्तैश्च मातङ्गैः वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैः सर्वैश्चोपचिताबलैः ततस्तं ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजो रश्मिमालिनम् तोरणस्थं महोत्साहं महासत्त्वं महाबलं महामतिं महावेगं महाकायं महाभुजं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैः अभिपेतुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाः शिताः भीतमुखाशराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धः शरैः शिरसि वानरः उत्पपातनदन्व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीरः सरथः सज्यकार्मुकः किरञ्शरशतैस्तीक्ष्णैः अभिपेदे महाबलः सकपिर्वारयामास तं व्योम्निशरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अध्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकारकदनं भूयो व्यवर्धत च वेगवान् सदूरं सहसोत्पत्य दुर्धरस्य रथे हरिः निपपात महावेगो विद्युत्राशिर्गिराविव ततः समतिताष्टाश्वं रथं भग्नाक्षकूबरं विहाय न्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षा उत्पेततुररिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेम्बरे मुद्गराभ्यां महाबाहुः यक्षस्य बिहतः कपिः
तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य समुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघान पवनात्मजः ततस्तां स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रघसो हरिम् भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलम् यशस्विनमवस्थितम् पट्टसेन शिताग्रेण प्रगसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमम् सताभ्याम् विक्षतैर्गात्रैः असृग्दिग्धतनूरुहः अभवत् वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरे शृङ्गम् समृगव्यालपादपम् जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलम् तदवशेषम् च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथान् रथैः सकपिर्नाशयामास सहस्राक्षैवासुरान् हतैर्नागैश्च तुरगैः भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन् रणे निहत्य वीरान् सबलान् सवाहनान् समीक्ष्य वीरः परिगृह्य तोरणम् कृतक्षणः काल इव प्रजाक्षये। इत्याश्रे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 40 सर्गः।